श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डं चतुस्त्रिंशः सर्गः। तस्या तद्वचनं श्रुत्वा हनुमान् हरिपुङ्गवः दुःखा दुःखाभिभूताय सान्त्वमुत्तरमब्रवीत्। अहं रामस्य सन्देशात् देवी दूतस्तवागतः वैदेही कुशली रामः सत्त्वां कौशलमब्रवीत्। यो ब्राह्ममस्त्रं देशाश्च वेदवेदविदां वरः सत्त्वां दाशरथि रामो देवी कौशलमब्रवीत्। लक्ष्मणश्च महातेज भर्तुस्तेऽनुचरः प्रियः कृतवान् जोकसन्तप्तः शिरसा तेऽभिवादयं वादनं सातयो कुशलं देवी निशम्य नरसिंहयोः प्रतिसंहृष्ट सर्वाङ्गी हनुमन्तमथाब्रवीत्। कल्याणी बत गातेयं लौकिकी प्रतिभाति मा एति जीवन्तमानन्दो नरं वर्ष शतादपि तयोः समागमे तस्मिन् प्रीतिरुत्पादिता भृता परस्परेण चालापं विश्वस्तौ तौ प्रचक्रतुः। तस्यास्तत्वचनं श्रुत्वा हनुमान् मारुतात्मजः सीताया शोकतप्तायाः समीपमुपचक्रमे यथा यथा समीपं स हनुमानुपसर्पति तथा तथा रावणं सा तं सीता परिशङ्कते। अहो दिक्कृतमिदं कथितं हि यदस्य मे रूपान्तरमुपागम्य स एवायं हि रावणः। तामशोकस्य शाखां तु विमुक्त्वा शोककर्षिता तस्यामेवानवद्याङ्गी धरण्यां समुपाविशत्। हनुमान् अतिदुःखार्थां तां दृष्ट्वा भयमोहिताम् अवन्दत महाबाहुस्ततस्तां जनकात्मजां साते चैनं भयसन्त्रस्ता भूमौ भूयो नैनमुदैक्षत। तं दृष्ट्वा वन्दमानं च सीता शशिनिबानना अब्रवीत् मुच्छ्रस्व वानरं मधुरस्वर मायां प्रविष्टो मायावि यदि त्वं रावणः स्वयम् उत्पादयसि मे भूयः सन्तापं तन्न शोभनं स्वं परित्यज्य रूपं यः परिव्राजकरूपवान् जनस्थाने मया दृष्टस्त्वं स एव हि रावणः। उपवासकृशां दीनां कामरूपनिशाचर सन्तापयसि मां भूयः सन्तापं तन्न शोभनम् अथवा नैतदेवं हि यन्मया परिशङ्कितम्। मनसो हि मम प्रीतिरुत्पन्ना तव दर्शनात् यदि रामस्य हूतस्वाम् आगतो भव भद्रमस्तु ते पृच्छामि त्वां हरिश्रेष्ठ प्रिया रामकथा हि मे। गुणान् रामस्य कथय प्रियस्य मम वानर चित्तं हरसि मे सौम्य नदीकूलं यथारयः। अहो स्वप्नस्य सुवता याहमेव चिराहृता प्रेषितं नाम पश्यामि राघवेण वनौकसं स्वप्नेऽपि यद्यहं वीरं राघवं सह लक्ष्मणं पश्येयं नावसीदेयं स्वप्नोऽपि मम मत्सरी नाहं स्वप्नमिमं मन्ये। स्वप्ने दृष्ट्वा हि वानरं न शक्योऽभ्युदय प्राप्तुं प्राप्तश्चाभ्युदयो मम किं नु स्याच्चित्तमोहोऽयं भवेद्बात गतिस्त्वयम् उन्मादजो विकारो वा स्यादयं मृगतृष्णिका अथवा नायमुन्मातो मोहो ्युन्मादलक्षणः। सम्बुद्ध्ये चाहमात्मानम् इमं वाचापि वनौकसम्।
इत्येवं बहुधा सीता सम्प्रदार्य बलाबलं रक्षसां कामरूपद्वान् मेनेतं राक्षसाधिपम् एतां बुद्धिं तदा कृत्वा सीता सा तनुमध्यमा न प्रतिव्याजहाराथ वानरं जनकात्मजा सीताया निश्चितं बुद्ध्वा हनुमान् मारुतात्मजः श्रोत्रानुकूलैर्वचनैस्तदा तां सम्प्रहर्षयन् आदित्य इव तेजस्वी लोककान्तशशीयता राजा सर्वस्य लोकस्य देवी वैश्रवणो यथा विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः सत्यवादी मधुरवाग् देवो वाचस्पतिर्यथा रूपवान् सुभगा सुभगश्रीमान् कन्दर्प इव मूर्तिमान् स्थानक्रोधे प्रहर्ता च श्रेष्ठो लोके महारथः बाहुच्छायाम वृष्टब्दो यस्य लोको महात्मनः अप्रकम्याश्रमपदान् मृगरूपेण राघवं शून्ये येनापनीतामि नीतासि तस्य द्रक्ष्यसि तत्फलम् अचिरात् रावणं सङ्ख्ये यो वदिष्यति वीर्यवान् क्रोधप्रमुक्तैरिषुभिर्ज्वलन् ज्वलद्भिरिव पावकैः तेनाहं प्रेषितो दूतस्त्वत्सकाशामिहागतः त्वद्वियोगेन दुःखार्तः सत्त्वं कौशलमब्रवीत् लक्ष्मणश्च महातेजा सुमित्रानन्दवर्धनः अभिवाद्य महाबाहुः सत्त्वं कौशलमब्रवीत् रामस्य च सखा देवी सुग्रीवो नाम वानरः राजा वानरमुख्यानां सत्त्वं कौशलमब्रवीत् नित्यं स्मरति ते रामः सुग्रीवलः सलक्ष्मणः दिष्ट्या जीवसि वै देहि राक्षसी वशमागता न चिरा द्रक्ष्यसे रामं लक्ष्मणं च महारथं मध्ये वानरकोटीनां सुग्रीवं चाभितौजसं चामितौजसम् अहं सुग्रीवसचिवो हनुमान् नाम वानरः प्रविष्टो नगरीं लङ्कां लङ्घयित्वा महौदधिं कृत्वा मूर्ध्निपदं यासं रावणस्य दुरात्मनः त्वां द्रष्टुमपयातोऽहं समाश्रित्य पराक्रमं नाहमस्मि तथा देवी यथा मामवगच्छसि विशङ्का त्यज्य त्यज्यतामेषा श्रद्धस्त्व इवदतो मम इत्याशये श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुस्त्रिंशः सर्गः।